जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 50 श्लोक नंबर 1। अथ 50 सर्गः। तमुद्वीक्ष्य महाबाहुः पिङ्गाक्षं पुरतस्थितं रोषेण महताविष्टो रावणो लोकरावणः। शङ्काहतात्मा दध्यौ स कपीन्द्रं तेजसावृतं किमेष भगवान् नन्दी भवेत् साक्षादिहागतः। येन शप्तोऽस्मि कैलासे मया प्रहसिते पुरा सोऽयं वानरमूर्तिः स्यात् किं स्विद्बाणोऽपि वासुरः। स राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमं कालयुक्तमुवाचेदं वचो विपुलमर्थवत्। दुरात्मा पृच्छतामेष कुतः किं वास्य कारणं वनभङ्गे च कोऽस्यार्थो राक्षसानां च तर्जने। मत्पुरीमप्रधृष्यां वै गमने किं प्रयोजनम् आयोधने वा किं कार्यं पृच्छतामेष दुर्मतिः। रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसिः भद्रन्ते नभिः कार्यात् मया कपे। यदि तावत् त्वमिन्द्रेण प्रेषितो रावणालयं तत्त्वमाख्याहि मा ते भूत् भयं वानरमोक्ष्यसे। यदि वैश्रवणस्य त्वं यमस्य वरुणस्य च चारुरूपमिदं कृत्वा प्रविष्टो नः पुरीमिमां विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरम्। तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे अनृतं वदतश्चापि दुर्लभं तव जीवितम्। अथवा यन्निमित्तस्ते प्रवेशो रावणालये एवमुक्तो हरिवरस्तदा रक्षो गणेश्वरम्। अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य च धनदेन न मे सख्यं विष्णुना नास्मि चोदितः। जातिरेव मम त्वेषा वानरोऽहमिहागतः दर्शने राक्षसेन्द्रस्य तदिदं दुर्लभं मया। वनं राक्षसराजस्य दर्शनार्थं विनाशितं ततस्ते राक्षसाः प्राप्ता बलिनो युद्धकाङ्क्षिणः। रक्षणार्थं तु देहस्य प्रतियुद्धामया रणे अस्त्रपाशैर्न शक्योऽहं बद्धुं देवासुरैरपि। पितामहादेशवरो ममापि हि समागतः राजानं द्रष्टुकामेन मयास्त्रमनुवर्तितम्। विमुक्तोऽप्यहमस्त्रेण राक्षसैस्त्वभिवेदितः केनचिद्रामकार्येण आगतोऽस्मि तवान्तिकम्। दूतोऽहमिति विज्ञाय राघवस्यामि तौजसः श्रूयतामेव वचनं मम पथ्यमिदं प्रभो। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 50 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।